ನಮಸ್ಕಾರ ಎಲ್ರಿಗೂ. ಇವತ್ತು ಸೂರ್ಯದೇವರು ಮಕರ ರಾಶಿಯನ್ನು ಪ್ರವೇಶಿಸುತ್ತಾರೆ. ಈ ದಿನವನ್ನು ಮಕರ ಸಂಕ್ರಾಂತಿ ಎಂದು ಆಚರಿಸಲಾಗುತ್ತದೆ. ಇವತ್ತು ಮಕರ ಸಂಕ್ರಾಂತಿ ಮತ್ತು ಈ ದಿನದಿಂದಲೇ ಉತ್ತರಾಯಣ ಶುರುವಾಗುತ್ತದೆ. ಇವತ್ತಿನಿಂದ 6 ತಿಂಗಳುಗಳ ಕಾಲ ಉತ್ತರಾಯಣ ಇರುತ್ತದೆ ಮತ್ತು ಉತ್ತರಾಯಣದ ದಿನಗಳು ರಾತ್ರಿಗಿಂತ ದೊಡ್ಡದಾಗಿರುತ್ತವೆ. ಈ ಪವಿತ್ರ ದಿನ ನಾವು ಶ್ರೀ ವಿಷ್ಣು ದೇವರೇ ಹೇಳಿದ ಒಂದು ಅದ್ಭುತ ಹಾಗೂ ಶಕ್ತಿಶಾಲಿ ಸೂರ್ಯದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳುವ. ಇವತ್ತು ಸೂರ್ಯದೇವರ ಮಂತ್ರವೇ ಯಾಕೆ ಕೇಳಬೇಕಂದ್ರೆ, ಸೂರ್ಯದೇವರು ಪ್ರತ್ಯಕ್ಷ ಬ್ರಹ್ಮ ಮತ್ತು ಅವರು ಅಂಧಕಾರವನ್ನು ನಾಶ ಮಾಡಿ ಬೆಳಕನ್ನು ತರುತ್ತಾರೆ. ಆಧ್ಯಾತ್ಮಿಕ ಜ್ಞಾನ ಹಾಗೂ ಪ್ರಜ್ಞೆಯನ್ನು ಕೂಡ ಸೂರ್ಯದೇವರು ಕೊಡುತ್ತಾರೆ. ಈ ದಿನದಂದು ಪ್ರಕೃತಿಯಲ್ಲಿ ಚೈತನ್ಯ ತುಂಬಿರುತ್ತದೆ. ಹಾಗಾಗಿ ಈ ದಿನ ಭಕ್ತಿ ಮತ್ತು ಸಾಧನೆ ಮಾಡಲಿಕ್ಕೆ ಉತ್ತಮವಾದ ದಿನ. ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ತಲಾ 108 ಬಾರಿ ಕೇಳಿದ್ರೆ 100 ಲಕ್ಷ ಪಟ್ಟು ಹೆಚ್ಚು ಫಲ ಸಿಗುತ್ತದೆ. ದುಷ್ಟಶಕ್ತಿಗಳ ಬಾಧೆ ಪರಿಹಾರವಾಗುತ್ತದೆ. ಕಷ್ಟ ಮತ್ತು ದುಃಖ ಹತ್ತಿರವೂ ಬರುವುದಿಲ್ಲ ಹಾಗೂ ಪಾಪನಾಶವಾಗುತ್ತದೆ. ಇವತ್ತು ಈ ಮೂರು ಕೆಲಸಗಳನ್ನು ಮಾಡಿ. ಮೊದಲನೇದು, ಬೆಳಿಗ್ಗೆ ಸ್ನಾನ ಮಾಡುವ ನೀರಿಗೆ ಎಳ್ಳನ್ನು ಹಾಕಿ ಸ್ನಾನ ಮಾಡಿ. ಯಾಕಂದ್ರೆ ಎಳ್ಳು ದುಷ್ಟಶಕ್ತಿಗಳನ್ನು ಅಥವಾ ನಕಾರಾತ್ಮಕ ಶಕ್ತಿಗಳನ್ನು ಹೀರಿಕೊಳ್ತದೆ. ಎರಡನೇ ಕೆಲಸ, ಸೂರ್ಯದೇವರಿಗೆ ಗಂಧ, ಅರಶಿನ, ಕುಂಕುಮ, ಅಕ್ಷತೆ ಹಾಗೂ ಹೂವು ಮಿಶ್ರಿತ ಶುದ್ಧ ಜಲವನ್ನು ಅರ್ಪಿಸಿ. ಜಲಾರ್ಪಣೆ ಮಾಡುವಾಗ ಪೂರ್ವ ದಿಕ್ಕಿಗೆ ಮುಖ ಮಾಡಿ ಮತ್ತು "ಓಂ ಆದಿತ್ಯಾಯ ನಮಃ" ಅನ್ನುವ ಮಂತ್ರವನ್ನು ಏಳು ಬಾರಿ ಹೇಳಿ. ಇವತ್ತು ಶ್ರೀ ವಿಷ್ಣು ದೇವರು ಶಂಕರಾಸುರ ಅನ್ನುವ ರಾಕ್ಷಸನನ್ನು ಸಂಹರಿಸಿದ್ದರು. ಹಾಗಾಗಿ ಇಂದು ಶ್ರೀ ವಿಷ್ಣು ದೇವರಿಗೆ ಪೂಜೆ ಮಾಡಿ ಜೀವನದಲ್ಲಿ ಸಕಾರಾತ್ಮಕತೆಯನ್ನು ಬರಮಾಡಿಕೊಳ್ಳಿ. ಇವತ್ತಿನ ಪುಣ್ಯಕಾಲ ಬೆಳಿಗ್ಗೆ 9:03ರಿಂದ ಸಂಜೆ 5:46ರ ಮಧ್ಯದ ಸಮಯ. ಈ ಸಮಯದಲ್ಲಿ ಪೂಜೆ ಮಾಡಿ ಮತ್ತು ಇವತ್ತು ಅಯ್ಯಪ್ಪ ದೇವರನ್ನು ಕೂಡ ಸ್ಮರಿಸಿಕೊಳ್ಳಿ ಹಾಗೂ ಒಂಬತ್ತು ಬಾರಿ "ಸ್ವಾಮಿಯೇ ಶರಣಂ ಅಯ್ಯಪ್ಪ" ಎಂದು ಹೇಳಿ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಇವತ್ತು ಯಾವ ದೇವರ ದೇವಾಲಯದಲ್ಲಿ ಪುಷ್ಯಾಭಿಷೇಕ ಯಾತ್ರೆಯನ್ನು ಹಮ್ಮಿಕೊಳ್ಳಲಾಗುತ್ತದೆ ಎಂದು. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಬಿ, ಶ್ರೀಕೃಷ್ಣ ದೇವರ ದೇವಾಲಯದಲ್ಲಿ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಚೆನ್ನಬಸಪ್ಪ ಉಳ್ಳಗಡ್ಡಿ. ಚೆನ್ನಬಸಪ್ಪ ಅವರೇ, ಭಕ್ತಿ ಮಾಡುವುದನ್ನು ಮುಂದುವರಿಸಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ಮಕರ ಸಂಕ್ರಾಂತಿಯ ಇನ್ನೊಂದು ಹೆಸರೇನು? ಎ ಧನು ಸಂಕ್ರಾಂತಿ, ಬಿ ಹಸಿರು ಸಂಕ್ರಾಂತಿ, ಸಿ ಕಂದು ಸಂಕ್ರಾಂತಿ, ಡಿ ಪೊಂಗಲ್. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ, ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಮಕರ ಸಂಕ್ರಾಂತಿ ವಿಶೇಷ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ "ಓಂ ಆದಿತ್ಯಾಯ ನಮಃ" ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನಮಾಮಿ ದೇವ ದೇವೇಶಂ ಭೂತಭಾವನಮವ್ಯಯಂ ದಿವಾಕರಂ ರವಿಂ ಭಾನುಂ ಮಾರ್ತಂಡಂ ಭಾಸ್ಕರಂ ಭಗಂ ಇಂದ್ರಂ ವಿಷ್ಣುಂ ಹರಿಂ ಹಂಸಂ ಅರ್ಕಂ ಲೋಕಗುರುಂ ವಿಭುಂ ತ್ರಿನೇತ್ರಂ ತ್ರ್ಯಕ್ಷರಂ ತ್ರ್ಯಂಗಂ ತ್ರಿಮೂರ್ತಿಂ ತ್ರಿಗತಿಂ ಶುಭಂ. ನಮಾಮಿ ದೇವ ದೇವೇಶಂ ಭೂತಭಾವನಮವ್ಯಯಂ ದಿವಾಕರಂ ರವಿಂ ಭಾನುಂ ಮಾರ್ತಂಡಂ ಭಾಸ್ಕರಂ ಭಗಂ ಇಂದ್ರಂ ವಿಷ್ಣುಂ ಹರಿಂ ಹಂಸಂ ಅರ್ಕಂ ಲೋಕಗುರುಂ ವಿಭುಂ ತ್ರಿನೇತ್ರಂ ತ್ರ್ಯಕ್ಷರಂ ತ್ರ್ಯಂಗಂ ತ್ರಿಮೂರ್ತಿಂ ತ್ರಿಗತಿಂ ಶುಭಂ. ನಮಾಮಿ ದೇವ ದೇವೇಶಂ ಭೂತಭಾವನಮವ್ಯಯಂ ದಿವಾಕರಂ ರವಿಂ ಭಾನುಂ ಮಾರ್ತಂಡಂ ಭಾಸ್ಕರಂ ಭಗಂ ಇಂದ್ರಂ ವಿಷ್ಣುಂ ಹರಿಂ ಹಂಸಂ ಅರ್ಕಂ ಲೋಕಗುರುಂ ವಿಭುಂ ತ್ರಿನೇತ್ರಂ ತ್ರ್ಯಕ್ಷರಂ ತ್ರ್ಯಂಗಂ ತ್ರಿಮೂರ್ತಿಂ ತ್ರಿಗತಿಂ ಶುಭಂ. ನಮಾಮಿ ದೇವ ದೇವೇಶಂ ಭೂತಭಾವನಮವ್ಯಯಂ. दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं। त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम्। इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं। दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं। त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम्। इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं। दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्। नमामि देवदेवेशं भूतभावनमव्ययं दिवाकरं रविं भानुं मार्तण्डं भास्करं भगम् इन्द्रं विष्णुं हरिं हंसम् अर्कं लोकगुरुं विभुं त्रिनेत्रं त्र्यक्षरं त्र्यङ्गं त्रिमूर्तिं त्रिगतिं शुभम्।